श्री हरये नमः। यस्मिन्नेतत् विघातं यतैदममवद् येन चेदं ययेतत् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। जन्माथो कर्म नाम स्फुटमिह गुणदोषादिकं वान यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी विभ्रच्छक्तिररूपोऽपि च बहुतररूपो बभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। नोतिर्यञ्चं नमर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसम् न द्रव्यं कर्मजातिं गुणमपि सदसद्वापि ते रूपमाहुः शिष्टं यत्स्यान्निषेधे सति निगमशतैः लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। मायायां बिम्बितस्त्वं सृजसि महदहंकार तन्मात्र भेदैः भूतग्रामेन्द्रियाध्यैः अपि सकल जगत् स्वप्न संकल्प कल्पम् भूयः संहृत्य सर्वं कमट इव पदान्यात्मना कालशक्त्या गंभीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। शब्द ब्रह्मेति कर्मे त्यणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानम् वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिदं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्ते या सावविद्या गुणफणिमतिवद् विश्वदृश्याभासम् विद्या त्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे संसारारण्यसद्यस्तृटनपरशुतामेति तस्मै नमस्ते। भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावतत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते। स्वप्नदृष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। यद्भीत्योदेति सूर्यो दहति च दहनो वातिवायुस्तथान्ये यद्भीताः पद्मजाध्याः पुनरुचितबलीनाहरन्ते नुकालम् येनैवारोपिताह्राङ् निजपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम्। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रिशानामैक्यरूपं त्रिभिरपि निगमैः गीयमानस्वरूपम्
तिस्रो वस्ताविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वां सत्यं शुद्धं विबुद्धं जयति तव वपुः नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणौ व्यञ्जनाधारभूतम् निर्मूलं निर्मलं तन् निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्गानामुनीनां निरुपमपरमानन्द सान्द्रप्रकाशम् दुर्वारं द्वादशारं त्रिशतपरिमिलत्षष्टिपर्वाभिवीतं सम्भ्राम्यत् क्रूरवेगं क्षणमनुजगदाचिध्यसन्धावमानम् चक्रं ते कालरूपम् यथयतु न तु मां त्वत्पदैकावलम्बम् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात् गोपिका जीवनस्मरणं गोविन्दा गोविन्दा